श्री गणेशाय नमः। श्री गुरुभ्यो नमः। श्री सरस्वत्यै नमः। संस्कृतकथा। चतुरः वृद्धः। एकस्मिन् ग्रामे कश्चन वृद्धः वनमार्गात् गतवान्। यदा सः मार्गे श्रान्तः जातः तदा एकस्य वृक्षस्य अधः छायायाम् उपविष्टवान्। तस्मिन् वृक्षे बहूनि फलानि, बहवः वानराः च आसन्। सः यद्यपि वृक्षम् आरोह्य फलानि स्वीकर्तुं समर्थः, तथापि वानरेभ्यः भयात् आरोहणं न कृतवान्। अतः सः तानि फलानि स्वीकर्तुम् उपायं चिन्तितवान्। यदि अहं शिलाखण्डैः वानरान् ताडयामि तर्हि वानरैः अपि फलैः मां ताडयन्ति इति। ततः शिलाखण्डैः वानरान् ताडितवान्। यथा वृद्धः वानरान् ताडितवान् तथा एव क्रुद्धाः वानराः अपि वृक्षस्य फलैः वृद्धं ताडितवन्तः। तानि फलानि स्वीकृत्य वृद्धः सन्तोषेण गतवान्। चतुरः खलु? चातुर्यं वरिष्ठं समाधानोपकरणं। धन्याः अस्मि। नमस्कारः। पुनर्मिलामः।